मनोज्ञमुखपङ्कजम् जगद्गुरुं जगत्पूज्यं विद्यातीर्थमहं श्रये भिद्यते हृदयग्रन्थिर्दृष्टे यस्मिन्निति श्रुतिः जगौ परावरं शान्तं तं विद्यातीर्थमाश्रये नटत्याननरङ्गेहि यस्य साक्षात् सरस्वती नटातिशमने दक्षं तं विद्यातीर्थमाश्रये वटमूलं परित्याज्य शृङ्गाग्रौ निवसन्यः तत्त्वं बोधयते भक्तान् दक्षिणास्यं तमाश्रये विषयाशां परित्याज्य वैराग्यं परमं श्रिताः मुनयो यत्कृपाभाजस्तं विद्यातीर्थमाश्रये द्यावा भूमिः जनयन् देव एक इति श्रुतिः यं वर्णयति सर्वेशं तं विद्यातीर्थमाश्रये तीरे तुङ्गातटिन्या यस्तत्त्वं शिष्यान् प्रबोधयन् आस्ते देशिकराजं तं विद्यातीर्थं समाश्रये स्थमपूर्वं श्रुतेर्यस्तु यथा वदवबोधयन् शिष्यान् धर्मपथासक्तान् कुरुते तमहं श्रये शिष्यान् धर्मपथासक्तान् कुरुते तमहं श्रये शिष्यान् धर्मपथासक्तान् कुरुते तमहं श्रये